आचमनम् ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः अङ्गवन्दनं केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर पवित्रं धृत्वा दर्भेश्वासीनः दर्भान् धारयमाणः प्रार्थना, प्रार्थना शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये प्राणायामः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ॐमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्सुवरोम् सङ्कल्पः हरि ओम् तत् श्रीगोविन्द गोविंद शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादीनां षष्टिसंवत्सराणां मध्ये प्लवनामसंवत्सरे दक्षिणायने वर्षऋतौ श्रावणमासे शुक्लपक्षे पौर्णमास्यामस्यां शुभतिथौ वासरस्तु भानुवासरयुक्तायाम् श्रविष्ठानक्षत्रयुक्तायाम् एवङ्गुण विशेषण अस्याम अस्याम् पौर्णमास्याम् शुभतिथौ श्रीमद्भगवत् आज्ञया भगवत्कैङ्कर्यरूपम् श्रीमन्नारायणप्रीत्यर्थम् अध्यायोपाकर्म करिष्ये तदङ्गम् काण्डऋषितर्पणम् करिष्ये तदङ्गं यज्ञोपवीतधारणं करिष्ये तदङ्गम् कावेरीमहास्नानम् करिष्ये यज्ञोपवीतधारणविधिः यज्ञोपवीतधारणमहामन्त्रस्य ब्रह्मा ऋषिः दृष्टुप्छन्दः त्रयी विद्या देवता यज्ञोपवीतधारणे विनियोगः यज्ञोपवीतं परमं पवित्रं प्रजापते यत्सहजं पुरस्तात् आयुष्यम् अग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः आचमनम् ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः अङ्गवन्दनं केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर उपवीतं भिन्नतन्तु जीर्णं कष्मलदूषितं विसृजामि जले ब्रह्मन् वर्चो दीर्घायुरस्तु मे प्रजापतिं काण्डर्षिं तर्पयामि प्रजापतिं काण्डर्षिं तर्पयामि प्रजापतिं काण्डर्षिं तर्पयामि सोमं काण्डर्षिं तर्पयामि सोमं काण्डर्षिं तर्पयामि सोमं काण्डर्षिं तर्पयामि अग्निं काण्डर्षिं तर्पयामि अग्निं काण्डर्षिं तर्पयामि अग्निं काण्डऋषिं तर्पयामि विश्वान् देवान् काण्डर्षीं तर्पयामि विश्वान् देवान् काण्डर्षीं तर्पयामि विश्वान् देवान् विश्वान्देवान् काण्डऋषीन्तर्पयामि सागुहिती देवताः उपनिषदः तर्पयामि सागुंहितीः देवताः उपनिषदः तर्पयामि सागुंहितीः देवताः उपनिषदः तर्पयामि याज्ञिकीर्देवताः उपनिषदः तर्पयामि याज्ञिकीर्देवताः उपनिषदस्तर्पयामि याज्ञिकीर्देवताः उपनिषदः तर्पयामि वारुणीर्देवताः उपनिषदः तर्पयामि वारुणीर्देवताः उपनिषदः तर्पयामि वारुणीर्देवताः उपनिषदः तर्पयामि ब्रह्माणग् स्वयं भुवं तर्पयामि ब्रह्माणग स्वयं भुवं तर्पयामि ब्रह्माणग स्वयं भुवं तर्पयामि सदसस्पतिं तर्पयामि सदसस्पतिं तर्पयामि सदसस्पतिं तर्पयामि समर्पणं कायेन वाचा मनसा इन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि ॐ इशे त्वा वायवस्थ उपायवस्थ देवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे हरिः ॐ हरिः ॐ अग्निमी पुरोहितं यज्ञस्य देवं होता आरं रत्नधातमं हरिहि ॐ हरिः ॐ अग्न आयाहि वीतये एृणानः हव्यदातये निहोता सत्सि बर्हिषि हरिहि ॐ हरिहि ॐ शन्नो देवी अभिष्टये आपो भवन्तु पीतये ए संयोः अभिस्रवन्तु नः हरिः ओम् हरिः ॐ ओम। अथातः दर्शपूर्णमासौ व्याख्यास्यामः प्रातरग्निहोत्रं हुत्वा अन्यमावहनीयम् प्रणीय अग्नि नत्वा दधाति नगतश्रियः अन्यमग्निम् प्रणयति हरिः ॐ हरिः ॐ मयरसत जभनलगलघुसम्मितं गौः घ्मा ज्मा क्ष्मा हरिः ॐ हरिः ॐ अयुण्लुक् एवं ऐ औज् हयवरट् लण््ञमगणनं जभञ्जघधश् जभघडधश् कफ चटतौ कपय कपयशर् हल इति माहेश्वराणि सूत्राणि वृद्धिरादैच् अदेङ्गुणः हरिः ॐ हरिः ॐ अथात छन्दसाम् विवृतिम् व्याख्यास्यामः हरिः ॐ हरिः ॐ गीर्णः श्रेयः धेनवः श्रीः रुद्रस्तु नम्यः भगोहि याज्या धन्येयं नारी पुत्रः हरिः ॐ हरिः ॐ अथातः सामयाचारिकान् धर्मान् व्याख्यास्यामः धर्मज्ञः समयः प्रमाणं वेदश्च चत्वारो वर्णाः ब्राह्मण क्षत्रिय वैश्य शूद्राः हरिः ओम हरिः ओम अथ कर्माणि आचारात् यानि गृह्यन्ते उदगयन पूर्वपक्षाहः पुण्याहेषु कार्याणि यज्ञोपवीतिना प्रदक्षिणं हरिः ॐ हरिः ॐ अथ प्रवक्ष्यामि पाणिनीयं मतं यथा हरिः ॐ अथ वर्णसमाम्नायः अथ नवादितः समानाक्षराणि द्वे द्वे स ह्रस्वदीर्घे नप्लुतः पूर्वं षोडशादितस्वराः शेषोऽव्यञ्जनानि हरिः ॐ हरिः ॐ अथातो धर्मजिज्ञासा हरिः ॐ हरिः ॐ अथातो ब्रह्मजिज्ञासा हरिः ॐ हरिः ॐ ॐ नमो ब्रह्मणे नमो नमोऽस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधिभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि आरब्धा वेदाः आरब्धा वेदाः आरब्धा वेदाः ॐ शान्तिः हरिः ॐ